श्रीमद् वाल्मीकिरामायणम् अरण्यकाण्डम् अष्टाविंशः सर्गः। करेण रामधनुर्गुणे निकृते अगस्त्यदत्तश्चापं दधानो रामः करविरतीचकार। तदमङ्गाद् गदा परिगृह्य अवनिमवतीर्णे खरे व्योमसानस्ता द्युसदो रामशिरसि कुसुमानि वर्षन्तो जयघोषैः प्रतुष्टुः। निहतं दूषणं दृष्ट्वा रणे त्रिशिरसा सह स्वस्याप्यभवस्त्रासो दृष्ट्वा रामस्य विक्रमं सदृष्ट्वा राक्षसं सैन्यम् अभिषज्ञं महाबलं हयमेकेन रामेण दूषणस्त्रिशिरा अपि तद्बलं हतभूयिष्ठं विमनाश् प्रेक्ष्य राक्षसः आससादकरो रामं तमुच्चिर्वासनं यथा विकृष्य बलवच्छापं नाराचान् रक्तभोजनान्। करश्चिक्षेप रामाय क्रुद्धाना नाशी विषानिव द्यां विदुन्वत् सुबद् बहुशो शिक्षयास्त्राणि दर्शयन् चचार ममरे मार्ग क्षौररथ गन्धकरः स सर्वाश्च दिशो बाणैः प्रदिशश्च महारथः। पूरयामास तं दृष्ट्वा रामोऽपि सुमद्धनुः ससायकैर्दुर्विषहैर् विस्फुलिङ्गैरिवाग्निभिः नभश्चकाराविवरं पर्जन्यैव वृष्टिभिः। तद्बभूवशितैर्बाणैः खररामविसर्जितैः पर्याकाशमनाकाशं सर्वतः शरसन्तुलम् शरजालावृतः सूर्यो न तदा स्म प्रकाशते अन्योन्यवद संरम्भात् उभयो सम्प्रयुध्यत। ततो नालीकनाराजैस्तीक्ष्णाग्रैश्च विकर्णिभिः आजगानरणे रामं तोत्रैरिव महाद्वीपं तं रथस्थं धनुष्पाणिं राक्षसं पर्यवस्थितं ददृशुः सर्वभूतानि पाशहस्तमिवान्तकं हन्तारं सर्वसैन्यस्य पौरुषे पर्यवस्थितं परिश्रान्तं महासत्त्वं मेने रामं करस्तदा। तं सिंहमिव विक्रान्तं सिंहविक्रान्तगामिनं दृष्ट्वा नो द्विजते रामसिंह क्षुद्रमृगं यथा। ततः सूर्यनिकाषेण रथेन महता खरः आससादात तं रामं पतङ्गैव पावकम्। ततोऽस्य सशरं चापं मुष्टिदेशे महात्मनः करश्चिच्छेद रामस्य दर्शयन् हस्तलाघवं स पुनस्त्वपरान् सप्त शरानादाय मर्मणि निजगानरणे क्रुद्धः शकाशनिसमप्रभान्। ततः शरसहस्रेण राममप्रति मौजसम् अर्दयित्वा महानादं ननादः समरे खरः। ततस्तत्प्रहतं बाणैः खरमुक्थैः सुपर्वभिः पपातकवचं भूमौ रामस्यादित्यवचिसम् सशरैरपि तश्क्रुद्धः सर्वगात्रेषु राघवः रराजसभरे समरे रामो विधूमोऽग्निरिव ज्वलन्। ततो गम्भीरनिर्हादं रामशत्रुनिबर्हणः चकारान्ताय सरिफो सञ्जयन् मन्महद्धनुः सुमहत्
वैष्णवं यत्तद्दद्धि सृष्टं महर्षिणां वरं तद्धनुरुद्यम्य खरं समभिद्धावतः ततः कनकपुङ्कैस्तु शरैः सन्नत पर्वति पर्वभिः चिच्छेद रामः संक्रुद्धः खरस्य समरे ध्वजम् मदर्शनीयो बहुधा विच्छिन्न काञ्चनां ध्वजः जगामधरणीं सूर्यो देवतानामिवाज्ञया तं चतुर्भिः करक्रुद्धो रामं गात्रेषु मार्गणैः विव्याधहृदि मर्मज्ञो मातङ्गमिवतो यदैः स रामो बहुभिर्बाणैः करकार्मुकान् निःसृतैः विद्धो रुधिरसिक्ताङ्गो बभूव रुषितो भृशं स धनुर्धन्विनां श्रेष्ठः संगृह्य परमाहवे उमोच परमेश्वासः षट्शरानभिलक्षितान् शिरस्येकेन बाणेन द्वाभ्यां बाहोरर्तापयन् अर्तापय त्रिभिश्चन्द्रार्धत्वक्रैश्च वक्षस्य बिजघानः ततः पश्चान् महातेजा नाराचान् भास्करोपमान् जघान राक्षसं क्रुद्धस्त्रयोदश शिलाशितान् रथस्य युगमेकेन चतुर्भिश्शवलान्ययान् षष्ठेन च शिरस्सङ्के चिच्छेदकरसाग्धसारथेः त्रिवेणुन् बलवान् द्वाभ्यामक्षं महाबलः द्वादशेन तु बाणेन खरस्य संकरं धनुः चित्वा वज्रनिकाषेण राघवः प्रहमन्निव त्रयोदशेनेन्द्रसमो बिभेदसमरेखरं प्रबन्नधन्वा विरथो हताश्वो हनसारथिः तदा पाणिक्वप्लुत्य तस्थौ भूमौ करस्तदा तत्कर्म रामस्य महारथस्य समेत्य देवाश्च महर्षयश्च अपूजयन् प्राज्जलयः प्रकृष्टास्तदा विमाना गगता समेताः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे अष्टाविंशः सर्गः।